ओम श्री परमात्मने नमः। अथ श्री विष्णुसहस्रनामस्तोत्रम् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकम् दैवतम् लोके किं वाप्येकम् परायणम् स्तुवन्तः कम् कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्म सर्वधर्माणाम् भवतः परमो मता किञ्च पन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः। तमेव चार्चय नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनम् विष्णु सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेत्। ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा। परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम्। पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम् विश्वम् विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानाम् परमागति। अव्ययः पुरुषः साक्षी क्षरेतज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरा। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थानुर्भूतादिर्निधिरव्यया। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरा। स्वयम्भू शम्भुरादित्यः पुष्कराक्षो महास्वना अनादिनिधनो धाता विधाता धातुरुत्तमा। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्टस्थविरो ध्रुवा। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दना प्रभूतस्त्रिककुग्धाम पवित्रम् मङ्गलम् वरम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदना। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणम् शर्म विश्वरेता प्रजाभवा अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शना। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युता वृषाकपिर्मेयात्मा सर्वयोगविनिःसृता। वसुर्वसुमनः सत्यः समात्मा संमितः समा अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दन वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृता चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजा। भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजा। अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जिता। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमा
वेद्यो वैद्य सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबल महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युति अनिर्देशवपुः श्रीमान् नमेयात्मा महादिदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गति अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दमणो हंसः सुपर्णो भुजगोत्तमा हिरण्यनाभः सुतपाः पद्मनाभप्रजापति अमृत्युः सर्वद्रक्सिंहः सन्धाता सन्धिमान् स्थिरा अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणा सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरा सुप्रसादप्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधना वृषाही वृषभो विष्णुर्वृषपर्वा वृषोधरा वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरा सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशना ऊजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापना रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युति अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरा औषधम् जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वर करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नया वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामसमीहनः यज्ञयीज्यो महेज्यश्च क्रतुः सत्रः सताङ्गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुरत् मनोहरो जितक्रोधो वीरबाहुरविदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मकुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणा गभस्तिनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः
आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातना शरीरभूतभृतभोक्ता कपीन्द्रो भूरिदक्षिणा सोमपो मृतपः सोमः पुरुजित्पुरुषोत्तमा विनयो जयः सत्यसन्धो दाशार्हः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमा अम्भो निधिरनन्तात्मा महोदतिशयोऽन्तका अजो माहार्हः स्वाभाव्यो जितामित्रः प्रमोदना आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमा महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरा वेदास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युत वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमा सुधन्वा खण्डपरशु दारुणो द्रविणः प्रदा दिवि स्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजा त्रिसामासामगः साम निर्वाणम् भेषजम् भिषक् सन्न्यासकृत्समः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशया गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छिवा श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम्बरा श्रीदस्त्रीश श्रीनिवास श्रीनिधि श्रीविभावना श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रया स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरा विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशया उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरा भूषयो भूषणो भूतिर्विशोकः शोकनाशना अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमा कालनेमीनिहा वीर शौरिः शूरजनेश्वरा त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरि कामदेवः कामपालः कामीकान्तः कृतागमा अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जया ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धना ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रिया महाक्रमो महाकर्मा महातेजा महोरगा महाकृतो महायज्वा महायज्ञो महाहवी स्तव्यस्तवः प्रियस्तोत्रम् श्रुतिस्तोतारणः प्रिया पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामया मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहवी सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणा शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुना भूता वासो वासुदेवः सर्वासु निलयो नला दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजिता विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शतानना एको नैकः स वक्तः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सला सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो धृताशीलश्चलश्चला अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरा तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरा प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजा चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धना इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमा उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचना अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरा महारदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निला अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः
सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापणा न्यग्रोदोदुम्बरोऽश्वत्थश्चानूरान्ध्रणिषूदना सहस्रार्चिर्सप्तजिह्वः सप्तेदा सप्तवाहना अमूर्तिरणघोचिन्त्यो भयकृतभयनाशना अनुर्बृहत्कृशस्थूलो गुणभ्रन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धना भारभृत्कथितो योगी योगीशः सर्वकामदा आश्रमश्रमणक्षामः सुपर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयितादमा अपराजितः सर्वसहो नियन्ता नियमो यमा सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणा अभिप्रायप्रियाहोर्ह प्रियकृत्प्रीतिवर्धना विहाय सगतिर्ज्योति सुरुचिरहुतभुग्विभो रविरविरोचनः सूर्यः सविता रविलोचना अनन्तो हुतभुगभोक्ता सुखदो नैकजोग्रजा अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुता सनात्सनात्तनतमा कपिलः कपिरव्यया स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुग् स्वस्ति दक्षिणा रौद्रः कुण्डली चक्री विक्रम्योर्जितशासना शब्दातिगः शब्दसः शिशिरः शर्वरीकरा अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरा विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थिता अनन्तरूपोऽनन्तश्रीरजितमन्युर्भयापः चतुरस्रोगभीरात्मा विदिशो व्यादिशो दिशा अनादिर्भूर्भुवो लक्ष्मी सुविरो रुचिराङ्गदा जननो जनजल्मादिर्भीमो भीमपराक्रमा आधारनिलयो धाता पुष्पहासप्रजागरा ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पना प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवना तत्त्वम् तत्त्वविदेकात्मा जन्ममृत्युजरातिगा भूर्भुवः स्वस्तरुस्तारः सपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहना यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुग् यज्ञसाधना यज्ञान्तकृत्यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयम् जातो वैखानः सामगायना देवकीनन्दनः स्रष्टा क्षितीशः पापनाशना शङ्खभ्रन्नन्दकी चक्री शारङ्गधन्वा गदाधरा रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधा ॐ नम इतीदम् कीर्तनीयस्य केशवस्य महात्मना नाम्ना सहस्रदिव्या नामशेषेण प्रकीर्तितम् य इदम् शृणुया नित्यम् यश्चापि परिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवा वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थि प्राप्नुयात् धर्ममर्थार्थि चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तदगतमानसा सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् ज्ञाति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्विता रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदा दुर्गान्नतितरत्ताशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्ति समन्विता वासुदेवाश्रयो मर्त्यो वासुदेवपरायणा सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्ता नाम शुभम् विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयम् नैवोपजायते इमम् स्तवमधीयानः श्रद्धा भक्ति समन्विता युज्येतात् सुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्य न लोभो नाशुभामति भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौः स चन्द्रार्कनक्षत्राखम् दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मना ससुरासुरगन्धर्वम् स यक्षोरगराक्षसम् जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वम् तेजो बलम् धृति
वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युत ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीणि लोकान्निव्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्यया इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयं प्राप्तु सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रयां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् हरि ओम् तत्सत् हरि ओम् तत्सत् हरि ओम् तत्सत्।